प्राचेतसस्तु भगवन् प्राचेतसस्तु भगवन् न परो हि दक्षः न परो हि दक्षः त्वत्सेवनं व्यधितसर्ग त्वत्सेवनं व्यधितसर्ग विवृद्धिकामः विवृद्धिकामः आविर्बभूविथ तदा आविर्बभूविथ तदा लसदष्टबाहुः लसदष्टबाहुः तस्मै वरं ददिथताञ्च तस्मै वरं ददिथताञ्च वधूम् असिग्नीम् वधूम् असिग्नीम्. Now again let us repeat. प्राचेतसस्तु भगवन् प्राचेतसस्तु भगवन् न परो हि दक्षः न परो हि दक्षः त्वत्सेवनं व्यधितसर्ग त्वत्सेवनं व्यधितसर्ग विवृद्धिकामः विवृद्धिकामः आविर्बभूविथ तदा आविर्बभूविथ तदा लसदष्टबाहुः लसदष्टबाहुः तस्मै वरं ददिथताञ्च तस्मै वरं ददिथताञ्च वधूम् असिग्नीम् वधूम् असिग्नीम्. Now let us sing line by line slowly. प्राचेतसस्तु भगवन् न परो हि दक्षः प्राचेतसस्तु भगवन् न परो हि दक्षः त्वत्सेवनं व्यतितसर्ग विवृद्धिकामः त्वत्सेवनं व्यधितसर्ग विवृद्धिकामः आविर्बभूविथ तदा लसदष्टबाहुः आविर्बभूविथ तदा लसदष्टबाहुः तस्मै वरं ददिथताञ्च वधूम् असिग्नीम् तस्मै वरं ददिथताञ्च वधूम् असिग्नीम्. Now again let us sing line by line slowly. प्राचेतसस्तु भगवन् न परो हि दक्षः प्राचेतसस्तु भगवन् न परो हि दक्षः त्वत्सेवनं व्यतितसर्ग विवृद्धिकामः त्वत्सेवनं व्यधितसर्ग विवृद्धिकामः आविर्बभूविथ तदा लसदष्टबाहुः आविर्बभूविथ तदा लसदष्टबाहुः तस्मै वरं ददिथताञ्च वधूम् असिग्नीम् तस्मै वरं ददिथताञ्च वधूम् असिग्नीम्. Now let us sing the full sloka slowly. प्राचेतसस्तु भगवन् न परो हि दक्षः त्वत्सेवनं व्यधितसर्ग विवृद्धिकामः आविर्बभूविथ तदा लसदष्टबाहुः तस्मै वरं ददिथताञ्च वधूम् असिग्नीम्. Now again let us repeat the full sloka. प्राचेतसस्तु भगवन् न परो हि दक्षः त्वत्सेवनं व्यधितसर्ग विवृद्धिकामः आविर्बभूविथ तदा लसदष्टबाहुः
तस्मै वरं ददिथताञ्च वधूम् असिग्नीम्. Now let us practice how we should sing in the Parayanams. This version will be little bit faster, okay? प्राचेदसस्तु भगवन् अपरो हि दक्षः त्वत्सेवनं व्यतितसर्गविवृद्धिकामः आविर्बभूवि तथधा लसदष्टबाहुः तस्मै वरं ददितथाञ्च वधूम् असिग्नीम्. सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द. गुरुवायूरप्पा चरणम्.